नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरच्चर्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदत्कमो उपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् वजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। चतुर्थोऽध्यायः। मैत्रेय उवाच एतावदुक्त्वा विररामशङ्करः पत्न्यङ्गनाशं ह्युभयत्र चिन्तयन् सुहृद्दिदृक्षु परिशङ्किता भवान् निष्क्रामती निर्विशदी द्विदाससा। सुहृद्दिदृक्षा प्रदिखाददुर्मनाका स्नेहादृदत्यश्रुकलातिबिह्वलां भवं भवान्यप्रतिपूरुषं दृशा प्रदक्षति वैक्षदयादवे पदुः ततो विनिश्वस्य सदी विहायतं शोकेन रोषेण च दूयदा हृदा पित्रोरगास्त्राण विमूढदीर्गृहान् प्रेम्णात्मनो योर्धमदात् सदां प्रियः तामन्वगच्छन् हृदविक्रमां सदीम् एकां त्रिनेत्रानुचरा सहस्रशः सपार्षदयक्षमणिमन्मदायदयः पुरो वृषेन्द्रस्तरसा गतव्यथाः तां सारिका कन्दुकदर्पणाम्बुज श्वेतादपत्रव्यजनस्रगादभिः गीताय नैर्दुन्दुभिः शङ्खवेणुभिः वृक्षेन्द्रमारोप्य विडङ्गिताययुः आब्रह्मकोशोर्जितयज्ञवैशसं विप्रर्जिषुष्टुं विबुधैश्च सर्वशः मृदावयः काञ्चननर्भचर्मभिर्निसृष्टभाण्डं यजनं समाविशत् तामागतां तत्र न कश्चनाद्रिय द्विमानिदां यज्ञकृतो भयाजनः हृदे स्वसर्वजननीं च सादराः प्रेमाश्रुकण्ठ्य परिशस्वजर्मुदां सौन्दर्यसम्प्रश्नसमर्थवार्तयां मात्रा च मादृश्वभृशिश्च सादरं दत्तां सपर्यां वरमासनं च सा न दत्तपित्रा प्रतिनन्दिता सती अरुद्रभागं तमवेक्ष चाध्वरं पित्रा च देवे कृतहेळनं विभौ अनादृता यज्ञसदस्यधीश्वरी चुकोपलोगानिव दक्ष्यदीरुषा जगर्कसामर्ष विपन्नया गिरा शिवद्विषं धूमपदश्रमस्मयं त्वजेजसा भूतगणान् समुद्धितान् निगृह्य देवी जगदोऽभिशृण्वतः
श्रीदेव्युर्वाच न यस्य लोकेऽस्य दिशाय न प्रिय तदा प्रियो देहभृदां प्रियात्मनः तस्मिन् समस्तात्मनि मुक्तवैरगे हृदे भवन्दं कथमप्रतीपयेत् दोषान् परेषां हि गुणेषु साधवो गृह्णन्ति केचिन्न भवासृशाद्विजां गुणांश्च फल्गुणन् बहुलीकरिष्णवो महत्तमांस्तेष्वविदत् भवानकं नाश्चर्यमेतद्यदसल्सु सर्वदा महद्विनिन्दा गुणपात्मवादिषु शेर्षं मकापुरुषपादपांसु निरस्ततेजस्सु तदेव शोभनं यद्यक्षरं नाम गिरेरितं नृणां सकृत्प्रसङ्गादकमाशु हन्ति तत् पवित्रकीर्तिं तमलङ्क्य शासनं भवानको द्वेष्टि शिवं शिवेतरकां यत्पादपद्मं महदां मनोलिभिर्निषेविदं ब्रह्मरसा सभार्तिभिः लोकस्य यद्वर्षि चाशिदोऽर्थिन तस्मै भवान् द्रुह्यति विश्वबन्धवे किं वा शिवाक्यमशिवं न विदुस्त्वदेज्ञे ब्रह्मादयस्तमवगीर्य जडाश्मशाने तन्माल्यभस्मनृप पाल्यवसत्पिशाचै ये मूर्धभिर्दधतीतचरणावासृष्टं कर्णौ पिधाय नर निरयाद्यदकल्प ईशे धर्माभिधरस्य श्रेणिभिर्नृभिरस्यमाने चिन्त्यात् प्रहस्य रुषति सतीं प्रभुचेत् निज्वाकमसूनभि तदो विसृजेत् स धर्मः अधस्तवोत्पन्नमिदं कळेबरं न धारयिष्ये शितिकण्डगर्हिणः जग्दस्य मोहादिविशुद्धिमण्डितो जुगुप्सिदस्योदरणं प्रचक्षते न वेदवादाननुवर्तते मदिः स्वयेव लोके रमदो महामुनेः यदा गतिर्देव मनुष्ययो पृथक् स्व एव धर्मेण परं क्षिपेत्सितः कर्म प्रवृत्तं न निवृत्तम् अप्युर्तं वेदे विविच्यो भयलिङ्गमाश्रितं विरोधि तद्य गौपदैककर्तरि द्वयं तथा ब्रह्मणि कर्म नरर्चति मावपदव्यप्पितरस्मदास्तिदा या यज्ञशालासु न धूमवर्तभिः तदन्न तृप्तैरसुवृद्धपीडिता अव्यक्तिलिङ्गा अवधूतसेविताः नैतेन देहेन करे कृतागसो देहोद्भवानालमलं कुजन्मनां व्रीडा ममाभूत् कुजन प्रसङ्गद तज्जन्म दिग्यो महेदामवद्यकृत् गोत्रं त्वदीयं भगवान् वृषध्वजो दाक्षायणीत्याग यदा सुदुर्मनाः व्यपेदनर्मस्मितमाशु तद्यहं व्युत्सृक्ष्य एतत् कुणपं त्वदङ्गम् मैत्रेय उवाच इत्यद्वक्षे क्षमदज्जूह शत्रुघ्न क्षिदाबुधीचिन्निशसादशान्दवाक् स्पृष्ट्वा जलं पीददुकूलसंवृदा निमील्य दुर्ग्रागपदं समाविशत् कृत्वा समानावलिलौजिदासनां सोदानमुत्थाप्य च विचक्रदकां शनैः हृदि स्थाप्य धिरोयुजसि स्थितं कण्डोद्भ्रुवोर्मध्यमनिदातनानयत् एवं स्वदेहं महतां महीयसां मुहुत्समारोपितमङ्गमादराल् जिहासति दक्षरुषा मनस्विनी ददारगात्रेष्वनिलाग्निधारणाम् तदस्वभर्तुश्चरणाम्बुजासवं जगद्गुरो चिन्तयति च चापरं ददर्श देहो कथकल्मषः सदि सद्य प्रज्ज्वाल समाधिजाग्निनाम् तत्पश्यतां के भुवि चाद्भुतं महत् हाके दिवादस्सु महानजायदां हन्तप्रिया दैवतमस्य देवी जघावसून्केन सदि प्रकोपिताम् अहो अनाज्ञं महदस्य पश्यद प्रजापतेरस्य चराचरं प्रजाः जघावसून् यद्विमितात्मजा सति मनस्विनी मानमभीक्षमर्हति सोऽयं दुर्मर्ष हृदयो ब्रह्मधृक् च लोकेऽपकीर्तिं महतीमवाप्स्यति यदङ्गजां स्वां पुरुषद्विडुद्यदां न प्रत्यक्षेदं मृतते पराददः वदत्येवं जने सत्या दृष्ट्वा सुत्यागम् अद्भुतं दक्षं तत्पार्षदा हन्तुम् उदत्तिष्ठन्नुदायुधाः तेषामपाततां वेगं निशाम्य भगवान् भृगुः यज्ञघ्नघ्नेन यजुषा दक्षिणाग्नौ जुहावः अध्यर्युणाह्यूयमाने देवा उल्पेतु रोजसा ऋषभो नाम तपसा सोमं प्रात्वा सहस्रशः तैरलादायुधैर्सर्वे प्रदधासक गुह्यकाः हन्यमानादिशो भेजुर्षद्भिर्मा ब्रह्म तेजसा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे सदीदेहोत्सर्गो नाम चतुर्थोऽध्यायः
ശ്രീഹരേ നമഃ ശ്രീഹരേ നമഃ. ഗോപികാ ജീവനസ്മരണം ഗോവിന്ദ ഗോവിന്ദ. നാരായണ അഖില ഗുരു ഭഗവൻ നമസ്തേ. താങ്ക് യു.